पार्थाय प्रतिबोधितं भगवता नारायण स्वयं व्यासेन ग्रथितं पुराणमुनिना मध्ये महाभारतम्। अयोनेषु सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं निनादश्चै शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पनबाणकगोमुखः सहसैवाभ्यहन्यन्तः सशब्दस्तुमुलोऽभवत्। ततः शतैर्हयैरुक्ते महति स्मन्दने स्थितौ माधवपाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तीपुत्र युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्न विराटश्च सात्यकिश्च पराजितः। द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खं दद्मुः पृथक् पृथक्। सघोषधार्तराष्ट्राणां हृदयानि व्यदारयत् नाभश्च पृथिवीं चैव तुमुलवेणुनादयन्। अथ व्यवस्थितं दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः। ऋषिकेशं तदा वाक्यम् इदमाहो महीपते। ॐ यदाक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादाज्जनार्दन। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुर्भाग्यं भवेत्।